श्री देवी उपचार चतुष्षष्टि उपचारपूजा शुक्लाम्भरदरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये श्रीमहागणाधिपतये नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात्परं ब्रह्म तस्मै श्रीगुरवे नमः शिवादिगुरुभ्यो नमः ॐ अथ श्रीदेवी चतुष्षष्टि उपचारपूजास्तोत्रम् ॐ उषसि झटिति जागृहि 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 अतिकृपार्द्रकटाक्षनिरीक्षणैः जगदिदम् जगदम्बसुखीकुरु कनकमयवितर्दिशोभमानम् दिशि दिशि पूर्णसुवर्णकुम्भयुक्तम् मणिमयमण्टपमध्यमेहि मातः मयि कृपयाशु समर्चनं ग्रहीतुम् कनककलशशोभमानशीर्षम् जलधरलम्बि समुल्लसत्पताकम् भगवती तव संनिवासहेतोः मणिमयमन्दिरमेतदर्पयामि तपनीय मयि कमनीयमृदुलोत्तरच्छदां नवरत्नविभूषिता मया शिभिकेयं जगदम्बतेऽर्पितां कनकमयवितर्दि स्थापिते तूलिकाढये विविधकुसुमकीर्णे कोटिबालार्कवर्णे भगवति रमणीये रत्नसिंहासनेऽस्मिन् उपविशपदयुग्मम् हेमपीठे निधाय मणिमौक्तिकनिर्मितं महान्तम् कनकस्तम्भचतुष्टयेन युक्तम् कमनीयतमम् भवानि तुभ्यम् नवमुल्लोचम् अहं समर्पयामि दूर्वया सरसिजान्वितविष्णु क्रान्तया च सहितं कुसुमाढ्यं पद्मयुग्मसदृशे पदयुग्मे पाढ्यमेतदुदरीकुरु मातः गन्धपुष्पयवसर्षपदूर्वां संयुतं तिलकुशाक्षतमिश्रम् हेमपात्रनिहितं सहरत्नैः अध्यर्मेतदुदरीकुरु मातः जलजद्ध्युतिना करेण जाती फलतः कोललवङ्गगन्धयुक्तैः अमृतैरमृतैरिवातिशीतैः भगवत्याचमनम् विधीयताम् निहितं कनकस्य सम्पुटे पिहितं रत्नपिधानकेन यत् तदिदम् जगदम्बतेऽर्पितम् मधुपर्कं जननि प्रगृह्यताम् एतच्छम्पकतैलमम्भविविधैः पुष्पैः मुहुर्वासितम् न्यस्तं रत्नमये सुवर्णचषके भृङ्गैः भ्रमद्भिः वृतम् सानन्दम् सुरसुन्दरीभिरभितो हस्तैः धृतम् ते मया केशेषु भ्रमरभ्रमेषु सकलेष्वङ्गेषु चालिप्यते मातः कुङ्कुमपङ्कनिर्मितमिदम् देहे तवोद्वर्तनम् भक्त्याहं कलयामि हेमरजसा सम्मिश्रितम् केसरैः केशानामलकैः विशोध्य कस्तूरि गोदञ्चितैः स्नानं ते नवरत्नकुम्भसहितैः संवासितोष्णोदकैः दधिदुग्धघृतैः समाक्षिकैः सितया शर्करया समन्वितैः स्नपयामि तवाहमादराज जननि त्वां पुनरुष्णवारिभिः ये लोशीरसुवासितैः सुकुसुमैः गङ्गादितीर्थोदकैः माणिक्यामलमौक्तिकामृतरसैः स्वच्छैः सुवर्णोदकैः मन्त्रान् वैदिकतान्त्रिकान् परिपठन् सानन्दमत्यादरात् स्नानं ते परिकल्पयामि जननी स्नेहात्वमङ्गीकुरु बालार्कद्युतिदाडिमीयकुसुमप्रस्फर्धि सर्वोत्तमम् मातस्त्वं परिधेहि दिव्यवसनं भक्त्या मया कल्पितम् मुक्ताभिः ग्रथितं सुकञ्चुकमिदं स्वीकृत्य प्रीतप्रभं तप्तस्वर्णसमानवर्णमतुलं प्रावर्णमङ्गीकुरु नवरत्नमये मयार्पिते कमनीये तपनीयपादुके सविलासमिदं पदद्वयम् कृपया देवि तयोर्निधीयताम् बहुभिरगुरुधूपैः सादरम् धूपयित्वाम् भगवती तव केशान् कङ्कतैर्मार्जयित्वा सुरभिरविन्दैः चम्पकैश्चार्चयित्वाम् झटिति कनकसूत्रैर्जूटयान्वेष्टयामि सौवीराञ्जनम् इदम् अम्बचक्षुषोऽस्ते विन्यस्तम् कनकशलाकया मया यत् तन्न्यूनम् मलिनमपि त्वदक्षिसङ्गात् ब्रह्मेन्द्राद्याभिलषणीयतामियायाम् मञ्जीरे पदयोर्निदाय रुचिराम् विन्यस्य काञ्चिं कटौ हारमुरोजयोरनुपमां नक्षत्रमालां गले केयूराणि भुजेषु रत्नवलयश्रेणीं करेषु क्रमात् ताटङ्गे तव कर्णयोर्विनिदधे शीर्षे च चूडामणिं धम्मिल्ले तव देवि हेमकुसुमान्याधाय फालस्थले। मुक्ताराजिविराजमानतिलकं नासापुटे मौक्तिकम् मातर्मौक्तिकजालिकां चकुचयोः सर्वाङ्गुलीषूर्मिकाः कटयां काञ्चनकिङ्किणीर्विनिदधे रत्नावतंसं श्रुतौ मातः फालतले तवाति विमले काश्मीरकस्तूरिका कर्पूरा अगरुभिः करोमि तिलकं देहेऽगरागं ततः वक्षोजादिषु यक्षकर्दमरसं सिक्त्वा च पुष्पद्रवम् पादौ चन्दनलेपनादिभिः अहं सम्पूजयामि क्रमात् రత్నాక్షతైస్ పరిపూజయామే ముక్ధాఫలైర్వా రుచిైర్విద్దై అఖండితై దీయర్వా కాశ్మీరపండులైర్వా జననీ చంపకతైలమిదం పురో మృగమదోపయ పటవాసకం सुरभिगन्धमिदं च चतुस्समं सपदि सर्वमिदं परिगृह्यताम् सीमन्ते ते भगवति मया सादरं न्यस्तमेतत् सिन्दूरं मे हृदयकमले हर्षवर्षं तनोति बालादित्यद्युतिरिव सदा लोहिता यस्य कान्तिः अन्तर्ध्वान्तं हरति सकलं चेतसा चिन्तयैव मन्दारकुन्दकरवीरलवङ्गपुष्पैः त्वां देवी सन्ततम् अहं परिपूजयामि जातीजपावकुलचम्पककेतकादी नानाविधानि कुसुमानि च तेर्पयामि మాలతి వకుల హేమ కాంచనార కరవీర మాలతీవకుల హేమపుష్కానారరవీరకైతై కారిరికర్ణికాది పూజయామి శతపత్ర జగదంబతే మల్లికా వకుల చంపకాది అంబుజై సుకై సాదర पूजयामि जगदम्बते वपुः लाक्षासम्मिलितैः सिताभ्रसहितैः श्रीवाससम्मिश्रितैः कर्पूराकलितैः शिरैः मधुयुतैर्गोसर्पिशा लोडितैः श्रीकण्टागुरुगुग्गुलुप्रभृतिभिः नानाविधैर्वस्तुभिः धूपं ते परिकल्पयामि जननी स्नेहात्वमङ्गीकुरु रत्नालङ्कृतहेमपात्रनिहितैः गोसर्पिशालोडितैः दीपैः दीर्घतरान्धकारभिदुरैः बालार्ककोटिप्रभैः आताम्रज्वलद् रत्नदीपैस्तथा मातः त्वामहम् नीराजयां नीराजयाम्युच्चकैः मातस्त्वां दधिदुग्धपायसमहाशाल्यान्न सन्तानिकाः सूपापोषिताघृतैः स नागर संक्षौद्ररम्भाफलैः एलाजीरकहिङ्गुनागरनिशाकस्तुम्भरीसंस्कृतैः शाकैः साकमहम् सुधाधिकरसैः सन्तर्पयाम् अर्चयन् सापूपसूप पूपसूप दधिदुग्धसिताघृतानी सुस्वादुभक्तपरान्नपुरः सराणि शाकोलसन् मरिचिजीरकभाह्निकानि भक्ष्याणि भुङ्क्ष जगदम्ब मयार्पितानि क्षीरमेतदिदम् उत्तमोत्तमम् प्राज्यम् आज्यमिदम् उज्ज्वलं मधु अमृतोपमं पयः सम्भ्रमेण परिपीयतां मुहुः उष्णोदकैः पाणियुगं मुखं च प्रक्षाल्य मातः कलधौतपात्रे कर्पूरमिश्रेण सकुङ्कुमेन हस्तौ समुद्वर्तय चन्दनेन अतिशीतमुषीरवासितं तपनीये कलशे निवेशितं पठपूतमिदं जितामृतं शुचिगङ्गाजलम् अम्ब पीयताम् जम्वाम्ररम्भाफलसंयुतानि द्राक्षाफलक्षौद्रसमन्वितानि स नारिकेलानि स दाडिमानी फलानि ते देवि समर्पयामि कूष्माण्डकोशातकिसंयुतानि जम्बीरनारङ्गसमन्वितानि स बीजपूराणि सबादराणि फलानि ते देवि समर्पयामि कर्पूरेण युतैः లవంగసై తక్కుల చూర్ణాన్వితై సుస్వాదుక్రముకై సగౌరఖదిరై సుస్నిగ్ధజాతిపలై మాతత్రండుచి తాంబూలవల్లీదలై సందం ముఖమార్థమతులం ताम्बूलमङ्गीकुरु ये लालवङ्गादिसमन्वितानि तक्कोलकर्पूरविमिश्रितानि कोलकर्पूरविमिश्रितानि ताम्बूलवल्लीदलसंयुतानि पूगानि ते देवि समर्पयामि ताम्बूलनिर्जितसुतप्तसुवर्णवर्णम् स्वर्णाक्तपूगफलमौक्ति चूर्णयुक्तम् सौवर्णपात्रनिहितं सदिरेण सार्धम् ताम्बूलम् अम्बवदनाम्बुरुहे गृहाणा महति कनकपात्रे स्थापयित्वा विशालान् डमरुसदृशरूपान् बद्धगोधूमदीपान् बहुघृतम् अथ तेषु न्यस्य दीपान् प्रकृष्टान् भुवनजननि कुर्वे आरार्तिकं ते सविनयमय दत्त्वा जानुयुग्मं धरण्यां सपदि शिरसि धृत्वा पात्रमारार्तिकस्य मुखकमलसमीपे बसार्थं त्रिवारम् भ्रमयति मयि भूयात् ते कृपार्द्रः कटाक्षः अथ बहुमणिमिश्रैः मौक्तिकैस्त्वां विकीर्य त्रिभुवनकमनीयैः पूजयित्वा च वस्त्रैः मिलितविविधमुक्तां दिव्यमाणिक्ययुक्तां जननिकनकवृष्टिं दक्षिणां तेर्पयामि मातः काञ्चनदण्डमण्डितमिदं पूर्णेन्दुबिम्बप्रभं नानारत्नविशोऽभिहेमकलशं लोकत्रयाह्लादकम् भास्वन्मौक्तिकजालिकापरिवृतं महस्ते धृतम् छत्रं ते परिकल्पयामि शिरसि त्वष्ट्रा स्वयं निर्मितं शरदिन्दुमरीचिगौरवर्णैः विलसत् सुवर्णदण्डैः जगदम्बविचित्रचामरैस्त्वाम् अहम् आनन्दभरेण बीजयामि मार्ताण्डमण्डलनिभो जगदम्बयोऽयं भक्त्या मया मणिमयो मुकुरोऽर्पितस्ते पूर्णेन्दुबिम्बरुचिरं वदनं स्वकीयम् अस्मिन् विलोकयविलोलविलोचने त्वम् इन्द्रादयो नतिनतैः मुकुटप्रदीपैः नीराजयन्ति सततम् तव पादपीठम् तस्मादहम् तव समस्तशरीरमेतन् नीराजयामि जगदम्बसहस्रदीपैः प्रियगतिरतितुङ्गो रत्नपल्याणयुक्तः कनकमयविभूषः स्निग्धगम्भीरघोषः भगवति कलितोऽयम् वाहनार्थं मया ते तुरगशतसमेतो वायुवेगस्तुरङ्गः मधुकरवृत्तकुम्भन्यस्तसिन्दूररेणुः कनककलितघण्टा किङ्कणीशोऽभिकण्ठः श्रवणयुगलञ्चच्छामरो मेघतुल्यो जननि तव मुदे स्यान्मत् तङ्गमातङ्गः द्रुततरतुरगैः विराजमानं मणिमयचक्रचतुष्टयेन युक्तम् कनकमयममुं वितानमन्तं भगवति ते हि रथं समर्पयामि हयगजरथपथिशोभमानम् दिशि दिशि दुन्धुभिमेघनादयुक्तम् अतिबहुचतुरङ्गसैन्यमेतद् भगवती भक्तिभरेण तैर्पयामि परिधीकृतसप्तसागरम् बहुसम्पत्सहितं मयाम्बते विपुलम् प्रबलं धरणीतलाभिदम् दृढदुर्गम् निखिलम् समर्पयामि शतपत्रयुतैः స్వశీతై అతిసౌరభ్యయుతై పరాగబీతై భ్రమరీ ముఖరీకృతై అనంతై వ్యజనైస్వాం జగదంబ వీజయామీ భ్రమరలులోకుంతలా విగలమాల్య వికీర్ణరంగభూమి ఇయమతిరుచిరా నటీ నట तव हृदये मुदमातनोतु मातः मुखनयनविलासलोलवेणी विलसितनिर्जितलोलभृङ्गमालाः युवजनसुखकारिचारुलीलां भगवदि ते पुरतो नटन्ति बालाः भ्रमदलिकुलतुल्या लोलधम्बिल्लभाराः स्मितमुखकमलोऽध्यद् दिव्यलावण्यपूराः अनुपमितसुवेशा वारयोषा नटन्ती परभृतकलकण्ठ्यो देविदैन्यम् धुनोतु धमरुडिण्ढिमझर्झरझल्लरी भृगुरवद्रगडध्रगडादयः झटिति झाङ्कृत झाङ्कृत झाङ्कृतैः बहुदयं हृदयम् सुखयन्तु ते विपञ्चीषु सप्तस्वरान् वादयन्त्यः तव द्वारि गायन्ति गन्धर्वकन्याः क्षणं सावधानेन चित्तेन मातः समाकर्णयत्वं मया प्रार्थितासि

चतुरानो चतुराननादयः तदिहैकमुखेषु जन्तुषु स्तवनं कस्तव कर्तुमीश्वरः पदे पदे यत्परिपूजकेभ्यः सद्योश्चमेधाधिफलं दधाति तत्सर्वपापक्षयहेतुभूतं प्रदक्षिणं ते परितः करोमि रक्तोत्पला रक्तलताप्रभाभ्याम् धजोध्वरेखाकुलिशङ्किताभ्याम् अशेषबृन्दारकवन्दिताभ्यां नमो पदपङ्कजाभ्याम् चरणनलिनयुग्मं पङ्कजैः पूजयित्वा कनककमलमालां कण्ठदेशेऽर्पयित्वा शिरसि विनिहितोऽयं रत्नपुष्पाञ्जलिस्ते हृदयकमलमध्ये देवि हर्षं तनोतु अथ मणिमयञ्चकाभिरामे कनकमयवितानराजमाने प्रसदगरुधूपधूपितेऽस्मिन् भगवति भवनेस्तु ते निवासः एतस्मिन्मणिखचिते सुवर्णपीठे त्रैलोक्याभयवरदौ निधाय हस्तौ विस्तीर्णे मृदुलतरोत्तरच्छदेस्मिन् पर्यङ्के कनकमये निशीदमातः तव देवि सरोजचिह्नयो पदयोर्निर्जितपद्मरागयोः अतिरक्ततरेरलक्तकैः पुनरुक्तां रचयामि रक्तताम् अथ मातुरुषीरवासितं विजताम्बूलरसेन रञ्चितं तपनेयमये हि पट्टखे मुखगण्डूषजलं विधीयताम् क्षणमथजगदम्बमञ्चकेऽस्मिन् मृदुतलतूलिकया विराजमाने अतिरहसि मुदा शिवेन सार्द्रं सुखशयनं कुरु तत्र मां स्मरन्ती मुक्ताकुन्देन्दुगौरां मणिमयकुटां रत्नताडङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्राम् नानालङ्कारयुक्तां सुरमकुटमणिद्योतितस्वर्णपीठां सानन्दाम् सुप्रसन्नां त्रिभुवनजननीं चेतसा चिन्तयामि एषा भक्त्या तव मया देवीपूजा स्वीकृ यैनां सपदि सकलोन्मेपराधान् क्षमस्व न्यूनं यत्तत्तव करुणया पूर्णता मे तु सद्यः सानन्दमे हृदयकमले तेस्तु नित्यं निवासः पूजामिमां यः पठति प्रभाते मध्याह्नकाले यदि वा प्रदोषे धर्मार्थकामान् पुरुषोऽभ्युपैति देहावसाने शिवभावनेति पूजाम् इमाम् पठेन्नित्यम् पूजाम् कर्तुमनीश्वरः पूजा फलमवाप्नोति वाञ्छितार्थम् च प्रत्यहं प्रत्यहम् भक्तिसंयुक्तो यः पूजनम् इदं पठेत् वाग्वादिन्याः प्रसादेन वत्सरात्सकविर्भवेत् इति श्रीमत्परमहंसपरिव्रजाकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ देवी चतुष्षष्टि उपचारपूजास्तोत्रम् सम्पूर्णम् क्षमा प्रार्थना यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वं क्षम्यताम् देवी नारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी ओ